ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಪೆರಿಚಲ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಮತ್ತೊಮ್ಮೆ ಎಲ್ಲರಿಗೂ ತುಳಸಿ ವಿವಾಹದ ಶುಭಾಶಯಗಳು ಇವತ್ತು ನಾನು ಶ್ರೀ ಪುಂಡರೀಕ ಕೃತ ಶ್ರೀ ತುಳಸಿ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ಕೊಡ್ತೀನಿ ಈ ಸ್ತೋತ್ರವನ್ನು ತುಳಸಿ ವಿವಾಹದ ದಿನ ಹೇಳಿ ಎಲ್ಲರೂ ಆ ಕೃಷ್ಣ ದಾಮೋದರನ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗ್ರಿ ಬರೀ ಯಾವ ಥರ ಐತಿ ಸ್ತೋತ್ರ ಅಂತ ನೋಡೋಣ ನಮಸ್ತುಭ್ಯಂ ಜಗದ್ಧ ವಲ್ಲಭೆ यतो ब्रह्मादयो देवः सृष्टिस्थित्यन्तकारिणीः नमस्तुलसीकल्याणि नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवि नमः पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तिता वापि स्मृता वापि पवित्रयति मानवम् नमामि शिरसा देवीं तुलसीं विलसत्तनुं यां दृष्ट्वा पापिनो मर्त्यः मुच्यन्ते सर्वकिल्बीषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरं या विनर्हन्ति पापानि दृष्ट्वा वा पापीभिर्नरै नमस्तुलस्य तितरां यश्यः बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो नापरं तुलश्यानापरं किञ्चिद्वैवतं जगतीतले यथा पवित्रितो लोको संगेन वैष्णवः तुलश्यः पल्लवं विष्णुः शिर्षारोपितं कलौ आरोपयति सर्वाणि श्रेयां शीवरमस्तके तुलसां सकलदेवा वसन्ति सततं यतः अतस्तामर्चयल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्रधायिके इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमर्चयता नित्यं शोभनैः तुलसीधलैः तुलसी, तुलसी विद्या यशस्विनी धर्म्या धर्मानना देवी देवदेव मनप्रियां लक्ष्मीप्रियसखी देवी दौर्भूमिरचलाचला षोडसहितानि नामानि तुलशः कीर्तयन्नरः लभते सुतरां भक्तिमन्ते विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः पद्मिनी श्री तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायणमनप्रिये इति श्रीपुण्डरीककृततुलसीस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु जय श्रीकृष्ण